श्री विष्णु पंजर स्तोत्र महामंत्रस्य नारद ऋषिः अनुष्टुप छन्दः श्री विष्णु परमात्मा देवता अहं बीजं सोऽहं शक्तिः ओं ह्रीं कीलकं मम सर्वदेह रक्षणार्थं जपे विनियोगः ध्यानं परं परस्मात् प्रकृतेरनादिमेकं निविष्टं बहुधा गुहायां शर्वालयं सर्वचराचरस्थं नमामि विष्णुं जगदेकनाथम् ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणो हितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः उरुमे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णु दक्षिणं मधुसूदनः बाहुवै वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रो नारायणो रक्षेत् ललाटं गरुडध्वजः कपालौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशं श्रीवत्शाङ्कश्च सर्वेषाम् अङ्गानां रक्षको भवेत् पूर्वश्यं पुण्डरीकाख्य आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो वारुण्यां वायव्यं च जनार्दनः गदाधरस्तु कौवेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसङ्कटे नदीषु चारणे चैव चोरो व्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वरा रक्षन्तु देवतः सर्वा ब्रह्म विष्णु महेश्वरः जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यं नरसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता वालघाती च शूरापो वृषलीपतिः म्युच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा यस्तिद्वं पाठते स्तोत्रं विष्णुपञ्जरमुत्तमं म्युच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वविष्णुमयं जगत्।